शुद्धोदकस्नानं समर्पयामि। पयास्नानम् ॐ पयोखति भूपयो दिव्यान्तरिक्षे पयोधा पयस्वती प्रतिशा सन्तु मह्यम्मा। भगवते दुरात्मिका दुर्गायै नमः। पयास्नानं समर्पयामि। शुद्धोदकस्नानं समर्पयामि। शुद्धाङ्गाचमनीयं समर्पयामि। दधिस्नानम् ॐ दाधिकारो अकारिकाञ्जस्नोरस्य पाजिनः सुरभिनो मुखाकर्षण आयुङ्गितारिकथा। दुर्गायै नमः। दधिस्नानं समर्पयामि। दधिस्नानान्ते शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। शुद्धस्नानम् ॐ घृतं निर्विक्षे घृतमस्य तो निर्घृते स्फीतो घृतं पश्यताम अनुपदमा दुर्गायै नमः। घृतस्नानं समर्पयामि। स्नानान्ते शुद्धोदकस्नानं शुद्धाङ्गाचमनीयं जलं समर्पयामि। मधुस्नानम् ॐ मधुपाधारिताय ते मधुचरन्ति सिन्धवः माधुरीर्णः छन्दोखलिः मधुरकमुदोखसो मधुपार्थिवकुं रजः मधुजौरस्तु नः पिता मधुमानो वनस्पतिं मधुमास्तु सूर्यः माधुरीर्गावो भवन्तु नः। भगवते दुर्गात्मिकायै दुर्गायै नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। शर्करास्नानम् ॐ अपागुणदमनमय सखो सूर्ये सन्तको समाहितम् अपाकुरस्य जो रसदम्ब क्रीडामितममुपयामग्रहीतो क्षेत्रायित्वा दृष्टं क्रीणामि खते जो वीरेन्द्रायित्वा दृष्टतमम्। भगवते दुर्गात्मिकायै दुर्गायै नमः। शर्करास्नानं समर्पयामि। शर्करास्नानान्ते शुद्धोदकस्नानं शुद्धाङ्गाचमनीयं जलं समर्पयामि। पञ्चनद्यः सरस्वतीमपि यन्ति स्रोतसः सरस्वती तु पञ्चदासो देशे भवत्सरिता। भगवते दुर्गात्मिकायै दुर्गायै नमः। अमृतपञ्चास्नानं समर्पयामि। अमृतपञ्चास्नानान्ते शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। गन्धोदकस्नानम् ॐ त्वां गन्धर्वाः स्वामिन्द्र स्वां बृहस्पतिः त्वामोखते सोमो राजा विद्वान्विष्मादमुच्यत। भगवते दुर्गात्मिकायै दुर्गायै नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते शुद्धोदकस्नानं शुद्धाङ्गाचमनीयं जलं समर्पयामि। पुष्पोदक ॐ ओखतिः पूर्वा जाता देवेभ्यः श्रीयुगं पुरा मनैनुपब्रूणामहं सदन्तामानि सप्तच। पूर्वादा भगवते दुर्गात्मिकायै दुर्गायै नमः। पुष्पोदकस्नानं समर्पयामि। पुष्पोदकस्नानान्ते आचमनीयं जलं समर्पयामि। अथ विलेपनम् शुद्धोदक सर्वाङ्गस्नानीयम्। शुद्धबालः सर्वशुद्धबालो मणिबालसहस्रिणः श्वेताः श्वेताक्षो रुणते रुद्राय पशुपतये कर्णायामा अवलिप्ता रौद्रा नभो रूपाः पार्जन्याः। भगवते दुर्गात्मिकायै दुर्गायै नमः। शुद्धोदकस्नानं समर्पयामि। शुद्धाङ्गाचमनीयं जलं समर्पयामि। सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि। गन्धाक्षतैः सम्पूज्य अभिषेकः। ॐ विश्वेश्वरीं जगद्धात्रीं निद्राङ्गारकारिणीं निद्रां भगवतीं विष्णो रतुलां वेदसारो ब्रह्मोवाच त्वं स्वाहा त्वं सदात्मजे भरणकारा सुरात्मिका सदा त्वमक्षरे नित्ये तथा मात्रा कृतायता मात्रा कृता नित्याय अनुष्याय विशेषता त्वमेव
त्वमेव सद्या सावित्री त्वं देवी हरिणीता त्वयिदधायते विश्वं त्वयिदसृजते जगत् त्वयिदपालते देवी नमस्ते च सर्वदा उषश्चौषिष्टिरूपा त्वं श्रीरूपा च पालने ध्रुवासंगतिरूपान्ते जगतो जगन्मये महाविद्या महामाया महामेधा महाश्रुति महामोहा द्रौपदी महादेवी महासरी प्रकटे सर्वस्या कुलत्रय विभावनी कालरात्रे महारात्रे मोहरात्रे शतारुणा त्वं श्री त्वमेश्वरी त्वं ह्रीं त्वं बुद्धिर्बोधलक्षणा धनजा पुष्टि सदा तुष्टि त्वं शास्त्री शान्तिरेवता खड्गिनी शूलिनी घोरा घटनी चक्रणी तथा संघनी चापनी बाणा भुषुण्डी वर्गायुधा सौम्या सौम्यतरा शेषा सौम्येवस्पति सुन्दरी परा पराणां परमात्ममेव परमेश्वरी यच्चनिन्दित्वनिरस्तो सदसर्वा विराट्निके तस्य सर्वस्य आसक्ति सात्वं ये पूज्यते तदा यया तया जगत्सृष्टा जगत्पात्रयोजगत् स्वपित्रावदानेका कल्पांसो महेश्वरा शृणुतरीरगणा परमेशा नैव च कालिदासे रघुत्वं काल्तोरुं न किमान् भवेत् सातोस्तं प्रावैतैर्द्वारे देवि संयुता मोरे योगुरा दर्शा वसुरो मधुरे प्रभो प्रभो रङ्गजगस्वामी नियता